गतीः यामुषङ्गलिसन्तहस्ते भविष्यस्वरे शिवाङ्गिरत्रतां गोरमाहिगं तैः शिवेन वचसा त्वागिरिषाच्च तथा नश्वजगदयश्वमनुषमना अध्यवोचदधि वक्तात्र नमो दैव्यो विशतु अहीगुस्तु सर्वां जम्भयन् सर्वाः दयादुधान्याः असौ यस्ताम्रो अरुणमुदमुभृस्तु मङ्गलः। हे देवागं रुद्रा अभितो दिक्षश्रदा सहस्रशो वै जागुम्भेन येमहे असंयो वकल्पतिनीलकीम् सन्निदृशमृतहार्याः उदयनं विश्वाभूतानि च दृष्टो मृणयासिनः नमोऽस्तु सहस्राक्षाय हेषे अभूय चत्वारोहन्तेभ्यो करुणवः प्रणन्ति सन्वनस्वभयोरात्रयोज्यां यासदेहस्तैषां प्राता भगवावत अवदत्य धनुष्कलं सहस्राक्षुरेषु निषेधशय्यानां मुखा शिवान सुमना भव युध्यन्तरस्तभक्तिनावशर्यो बाणभागं मुखा अनेकं नश्येषव आभुरस्न संगतिः यते हेतुर्मेरुष्टमहस्ते बभूवते धनः तयास्मान् विश्वतस्तमस्मया परिभुजा नमस्ते स्वायुभागानाददाय विष्णवे उपाभ्यामभिते नमो बाहुभ्यां तव संवरे परिते धन्वनो हेतुरस्मानुदस्य विश्वतः अभोजयुक्तधारे अस्मन्निधेयितं नमस्तेऽस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय महादेवाय नमः। नमो हिरण्यवाहवे शयनान्ये दिशां पतये नमो नमः। वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः। अस्मञ्जराय तुषेमदेवत्रीणां पतये नमो नमः। स्वपुरुषायुवं यातनेन्द्राणां पतये नमो नमः। हरिकेशाय उपवेशने पुष्टानां पतये नमो नमः। भवस्य हेत्यजगतां पतये नमो नमः। रुद्राय तथाग्ने क्षेत्राणां पतये नमो नमः। श्रोतायाहं ध्यायवनानां पतये नमो नमः। रोहिताय सपतये वृक्षाणां पतये नमो नमः। मन्त्रिणे वाणिजाजकक्षाणां पतये नमो नमः। ध्रुवन्तये वारवस्कृताय औषधीनां पतये नमो नमः। उच्चैर्घोषाय क्रन्दयते पत्नीनां पतये नमो नमः। कृत्स्नवेदाय धावते सत्त्वनां पतये नमः। नमः सहमानाय व्याधिनः व्याधिनीनां पतये नमो नमः। कपोपाय निषङ्गिणे सेनानां पतये नमो नमः। निषङ्गिणे शुभमते तत्कराणां पतये नमो नमः। पञ्चमे पर्यन्तरे स्थायोनां पतये नमो नमः। निषेरवे परिद्रायारण्यानां पतये नमो नमः। श्रुतानुघ्रोविभागं बद्धोपश्यतां पतये नमो नमः। अशुभघोरकञ्जक्षत्रकृन्तानां पतये नमो नमः। उष्णीषणे गिरिधराय गुरुंसानां पतये नमो नमः। नमैषुमद्रोदन्ताविभ्यस्तवों नमो नमः। आतन्वानेभ्यः प्रकृतधारेभ्यस्तवों नमो नमः। आयुष्यभ्योसृजभ्यस्तवों नमो नमः। अश्वभ्यो नमो नमः। आसीनेभ्यः शयानेभ्यस्तवों नमो नमः। तपद्भ्यो जाग्रद्भ्यस्तवों नमो नमः। तिष्ठद्भ्यो दावद्भ्यस्तवों नमो नमः। सभाभ्यः सभापतिभ्यस्तवों नमो नमः। अश्वेभ्यो अश्वपतिभ्यस्तवो नमः। नमः व्याधिनेभ्यो विविध्यन्तेभ्यस्तवों नमो नमः। वरुणाभ्यः हतेभ्यस्तवों नमो नमः। वृक्षेभ्यो वृक्षपतिभ्यस्तवों नमो नमः। व्रातेभ्यो व्रातपतिभ्यस्तवों नमो नमः। गणेभ्यो गणपतिभ्यस्तवों नमो नमः। विरूपेभ्यो विश्वरूपेभ्यश्च वां नमो नमः। महद्भ्यः स्वलगेभ्यश्च वां नमो नमः। रथिभ्यो रथेभ्यश्च वां नमो नमः। रथेभ्यः रथपतिभ्यश्च वां नमो नमः। सेनाभ्यश्च सेनाभ्यश्च वां नमः। नमः शत्रुभ्यः सङ्गृहीतृभ्यश्च वां नमो नमः। तक्षभ्यो रथकारेभ्यश्च वां नमो नमः। कुलालेभ्यः कर्मारेभ्यश्च वां नमो नमः। पुञ्जिष्टेभ्यो निषादेभ्यश्च वां नमो नमः। विषुगुभ्यो धन्वगुभ्यश्च वां। नमो नमो मृगयुभ्यश्च निभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः। नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मीढुष्टमाय शेषुमते च नमो हरस्वाय च वामनाय च नमो बृहते च परिशीयसे च नमो वृद्धाय च संवृध्वने च नमो अग्र्याय च प्रथमाय च नमः आशवे च धीराय च नमः शीघ्रियाय च शीघ्राय च नमः ऊर्म्याय च वश्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अवगन्धाय च नमो जघन्याय च बुद्ध्याय च नमः शोभ्याय च प्रतिशर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्गाय च फल्याय च नमः श्लोक्याय च अवधान्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च सुरधाय च नमः सोराय च नमो मिने च वरुषिणे च नमो भीमिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हरण्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे शेषधिमते च। మంత్రాలు వినండి, మంత్రాలు వినండి। नमो दूताय च प्रहिताय च नमो निषङ्गिणे शेषधिमते च नमस्तेक्ष्णेषवे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः सृक्षाय च पक्षाय च नमः काट्याय च नीत्याय च नमः सूर्याय च सरस्याय च नमो नाद्याय च वैधन्ताय च नमः कूप्याय च वत्याय च नमो वर्षाय च वर्षाय च नमो मेघ्याय च विद्युत्याय च नमः इन्द्रियाय च तक्ष्याय च नमो वाक्याय च रेष्म्याय च नमो वास्तव्याय च वास्तुपाय च हर हर महादेव। ॐ नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च कूल्याय च नमः पार्याय च भार्याय च नमः प्रचरणाय चोत्तरणाय च नमः तार्याय च लाध्याय च नमः शश्याय च फेन्याय च नमः शिगत्याय च प्रवाह्याय च नमः हिरण्याय च प्रपक्ष्याय च नमः जगंसलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमः कल्प्याय च केशाय च नमो हर्वय्याय च निवेश्याय च नमः पावं संव्याय च रजस्याय च नमः शुष्याय च हरिष्याय च नमो लोभ्याय च लभ्याय च नमः भूर्भ्याय च शून्याय च नमः पन्याय च पर्णसख्याय च नमो पधर्माणाय च विघ्नते च नमाक्षितते च प्रक्षितते च नमो वक्रिकेभ्यो देवानागं हृदयेभ्यो नमो विच्छिन्नवत्केभ्यो नमः निर्हतेभ्यो नमामि भक्तेभ्यः। द्राभे अन्धतस्पदे दरिद्रं नीललोहिता येषां पुरुषाणामेषां पशूनां मा भेर्मा रोमो एषां किञ्चना ममतु याते रुद्र शिवा तनो शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजे तया मृणदेवते इमागुं रुद्राय तवते गभक्तने क्षयद्वीराय प्रभरामहे मतम्। तथा नष्टमशत्रुपदे चतुष्पदे विश्वं पश्यङ्ग्रामे अश्वम् अनातुरम् मृडानो रुद्रोतरामयस्कुभिक्षयद्वैराय नमसारुधेमते यच्छस्तयोश्च मनुरायजे प्रजातरश्च रुद्रप्रणीतो मानो महान्तमसमानो अर्थकं मानवक्षन्तमसमानवक्षिदम् मानवधीः पितरं मोतमातरं प्रियामानस्तनुगो रुद्ररीरिषः मानस्तौकेतरये मानायुष्मानो गोषुमानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितोऽवधीर विश्वं तो नमसा विधेमते आरात्ते गोघ्नसपौरुषग्ने क्षयद्वीराय सुम्रमस्मेते अस्तु रक्षाजनो अधि च देव भूषधातरः शर्म यच्चद्विबृहाः स्तुहि श्रुतङ्गत्तशतं निवानं मृगन्न भीममुपहस्रमुखम् मृगाजरित्रेण द्रष्टवानो अन्यन्ते अस्मन्नवपन्तु सेनाः परिणो रुद्रस्य हेतर्गुणक्तपरित्वेषस्य धर्मचरघायोः अवस्थिरा भगवद्भक्तनुष्वमेध्वस्तोकाय तन्राय मृळया मीढश्च शिवो न सुमना भव परमे वृक्ष आयुधन्यथाय संवसानाचरपुनाकं विगिरिभिविलोहित नमस्तेऽस्तु भगवः यास्ते सहस्रं ह्यातयोन्यमस्मन्नव बन्धुताः सहस्राणि सहस्रशो ये रुद्राणि भूम्याम् तेषाकं सहस्रयोजने वधन्वानि धन्वसि अस्मिन् महत्यर्णवे अन्तरिक्षे भवाभि नीलग्रीवास्य दिगण्ठाः सर्वा आधाः क्षराचराः नीलग्रीवास्य दिगण्ठादिलगुं रुद्रामुपश्रिताः ये वृक्षेषु षट्पञ्जरा नीलग्रीवाविलोहिताः ये भूतानामधिपतयो विशिखाधक्कभद्दिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जलान् ये पथां पतिरक्षय ऐलभृदाय व्युधाः ये तीर्थानि प्रचरन्ति शृगावन्नो निषङ्गिणः य एतावन्तश्च भूयागं सप्तदिशो रुद्रावितिष्ठिरे तेषागं सहस्रयोजने वधन्वानि सन्ति नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिवि येषामन्नं वातो वर्षमिषमस्तेभ्यो दशप्राचेर्दश दक्षिणा दश प्रतिदशोदीदशोर्ध्वास्तेभ्यो नमस्ते रामृणयन्तु जयन्ति नो श्रेष्ठं भोजं वेददामि ॐ शान्ति शान्ति शान्तिः। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्रव्यो अक्षयोषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु। ॐ शान्ति शान्ति शान्तिः। अग्रा विष्णो सजोषेमावर्धन्तु वाङ्गिरः यमुनैर्वागेभिरागतं वादश्च मे प्रसवश्च मे प्रगतिश्च मे प्रसिद्धिश्च मे धीतिश्च मे कृतुश्च मे परश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पानश्च मे ध्यानश्च मे षष्ठ मे चित्तञ्च महाधीतञ्च मे वाक्ष मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च मोजश्च मे साहस्य आयुश्च मे जरा च महात्मा च मे तनुश्च मे शर्म च मे वर्म च मे अङ्गानि च मे स्थानि च मे मनोगं च मे शरीराणि च मे। ॐ शान्ति शान्ति शान्ति। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दिशाङ्गुलं पुरुषये वेदकं सर्वं यद्भूतं यच्च भव्यं उतामृतत्वशेषानः यदन्नेनातिरोहति एतावानस्य महिमा अरोध्यायागुष्टगोरुषः पादोऽष्टविभूतानि त्रिपादश्यामृतं त्रिपादोऽपुरुषः पादोऽशेह भवात्मनः ततो विश्वं यत्कामदो साधनानसने अभि तस्मात् विरामयायत विराजोऽधिपुरुषः स जातोच्चरिष्यत पश्चाद्धो मधोः। षष्ठासीदाद्यं ग्रीष्मयुग्म शरद्धविः सप्तास्यासन् परिषयः त्रिसप्तसमिधकृताः देवायज्ञन्तन्भाराः अवध्रन् पुरुषं पशुं तं यज्ञं बर्हसि प्रोक्षन् पुरुषं जातमग्रतः तेन देवायजन्ता साध्यार्षयस्ते तस्मात् यज्ञात् सर्वहुतः सम्भृतं वृषदाध्यं पशोगुस्तागुश्चक्रे वायव्यानो आरण्यान् ग्राम्यास्ते तस्माद्विराळजायत विराजोऽधिपुरुषः स जातोच्चरिष्यत पश्चात् भोमनसो पुरः।